ज्ञानमूलं गुरुमूर्ति पूजामूलं गुरुपदं मन्त्रमूलं गुरुवाक्यं मोक्षमूलं गुरुकृपा विश्वानि देव सवितुर्दुरितानि पराशुव तदपदनन्तन्नाशुव नमो नमः सर्वेभ्यो। अद्य अहम् अस्मिन् वीडियो मध्ये पुराणविषये किञ्चित् वदामि। पुराणं भवति इति पुराणं। पुराणानि अस्माकं सनातनसंस्कृतेः मूलभूता आधारभूता ग्रन्थाः। पुराणानां रचयिता भगवान् वेदव्यासः। वेदव्यासस्य पितुः नाम पराशरः, माता सत्यवती। भगवतः वेदव्यासस्य मूलनाम कृष्णद्वैपायनः। तेन चत्वारः वेदाः विस्तरितः, अतः कृष्णद्वैपायनः संज्ञा प्राप्तः। तेन 18 पुराणानामपि रचना कृता। तस्मिन् विषयाणां समावेशो सञ्जातः, यथा वर्णधर्माणां धर्मः, भारतीयसंस्कृति, मानवसामान्यधर्मः, भारतीय इतिहास, विश्वभूगोलं, ब्रह्माण्डकोश, सांख्यदर्शनं, योगदर्शनं, जप्तपर्वतनियम, कर्म ज्ञान भक्तियोग, राजवंशकथा तथा भगवतः अवताराणां कथा समाहितो वर्तते। यथा पुराणानां पञ्चलक्षणं। सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणम्। सर्ग प्रतिसर्ग वंश मन्वन्तराणि वंशानुचरितम् एतदः पुराणस्य पञ्चलक्षणमस्ति। सर्ग अर्थात् सृष्टि उत्पत्तिवर्णनं, प्रतिसर्ग अर्थात् प्रलयस्य सृष्टेः पुनरुद्भवस्य वर्णनं, वंश वेदानां ऋषीणां च वंशावल्यवर्णनं, मन्वन्तराणि प्रत्येकं मनोः काल तत्कालः घटितानां वृत्तानां च वर्णनं, वंशानुचरितम् एवं अन्ते वंशानुचरितं सूर्यचन्द्रादि वंशजनां नृपाणाम् इति वृत्तात्मकं वर्णनम् एतद् वंशानुचरितं। तत्पश्चातः संस्कृतेः एक विशिष्टता अस्ति। एके एव श्लोके 18 पुराणानां नामाङ्कितं वर्तते। यथा मद्वयं भद्वयं चैव वत्रयं व चतुष्टयम् अन्नापलिङ्गपुष्कानि पुराणानि प्रचक्षते। मद्वयम् अर्थात् मत्स्यपुराण, मार्कण्डपुराण, भद्वयं भविष्यपुराण, भागवतपुराण, वत्रयं ब्रह्मवैवर्तपुराण, ब्रह्माण्डपुराण, ब्रह्मपुराण, व चतुष्टयं विष्णुपुराण, वामनपुराण, वराहपुराण एवं वायुपुराण। अन्नापलिङ्गपुष्कान् अग्निपुराण, न नारदपुराण, प पद्मपुराण, लि लिङ्गपुराण, क गरुडपुराण, कु कूर्मपुराण, स्क स्कन्दपुराण एतदः 18 पुराणानि सन्ति। अन्ते अहं प्रचलितः भागवतपुराणस्य एकं श्लोकं वदामि, तत्पश्चात् मम वाणी मम वाक्यं विरामं करोमि। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। अस्तु, जय हिंद, धन्यवाद।